నిన్నే కూడా ట్రైన్ समस्तोपचारान् समर्पयामि। ओम ब्रह्मणस्पदे त्वमस्य यन्तासोऽन्तस्य मोहितनयन्त जिन्वा विश्वन्दर्भद्रं यदवन्ति देवाः विदधे सुवीराः महावृत्ते नमः। सर्वोपचारार्थे वेदोक्तमङ्गलनीराजनं सन्दर्शयामि। आचमनीयमाचमनीं समर्पयामि। रक्षां धारयामि। ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पान् भवति चन्द्रमा विराजति सूर्यो येन विराजति राज्येन विराजति तेन अस्मान् ब्रह्मणस्पते विराजसमिधं कुरु ओमेदादौ स्वरं प्रार्थना करिष्ये। ओम वागीशाद्यास्मनः सर्वाभ्यानाः विघ्नेश्वर महाभाग सर्वलोक नमस्कृता मया रब्धमिदं कर्म निर्विघ्नं कुरु सर्वदा। नमो नमो गणेशाय नमस्ते श्रीसूनवे निर्विघ्नं कुरु देवेश नमामित्वाधिपा पराधसहस्राणि क्रियन्ते अहमिषमया दासोऽयं मां श्रीमहागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीमहे येनामविद्यमतो श्रीमहासरस्वत्यै नमः। वेदवादस्य वर्तनिमुरो विश्वस्य बृहतः वेदाये अध्यासते श्रीवेदपुरुषाय नमः। शङ्कारूपेण मच्चित्तं पङ्गीकृतमभोर्यया किङ्करेयस्य सामाय शङ्कराचार्यमाश्रये। प्रह्लादवरदो देवो यो नृसिंहः परो हरिः नृसिंहो वासकं नित्यं तं नृसिंहगुरुं भजे। श्रीसच्चिदानन्दशिवाभिनव्य नृसिंहभारत्यभिधान्यतेन्द्रा विद्यानिधिं मङ्गलनिधिं सदात्मनिष्ठां भजे मानवशम्भुरूपान् सदात्मध्याननिरतं विषयेभ्यः पराङ्मुखम् नौमि शास्त्रेषु निष्णातं चन्द्रशेखरभारती विवेकिनं
जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विदुषेखरभारतीम् पञ्चाशल्लिपिभिर्विभक्तमुखतोत्पन्मध्यवक्षस्थला भास्वन्नो निनिबद्धचन्द्रशकला मापीनतुङ्गस्थली मुद्रामक्षगुणं सुधाढ्यकलशं विद्यां च हस्ताम्बुजैः बिभ्राणां विशदप्रभां त्रिनयनां वाग्देवतामाश्रये ध्यायेन् नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगफलाभीतिहस्तं प्रसन्नम् पद्मासीनं समन्तास्तुगमवरगणैर्व्याघ्रकृत्यं वसारम् विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् आरोग्यं पद्मबन्धुर्वितरतु नितरां सम्पदं शीतरश्मिः भूलाभं भूमिपुत्रः सकलगुणयुतां वाग्विभूतिं च सौम्यः सौभाग्यं देवमन्त्रे रिपुभयशमनं भार्गवशौर्यमार्गिः दीर्घायुस्सैन्धिकेयो विपुलतरयशः केतुराचन्द्रतारम् अरिष्टानि प्रणश्यन्तु मे स्वग्रहाः कुर्वन्तु मङ्गलम् विद्युद्दामसमप्रभां मृगपरिस्कन्धस्थितां भीषणा कन्याभिः करबालकेटविलसद्धस्ताभिरासेविता हस्तैश्चक्रगदासिकेटविशिकांस्तापं गुणं तर्जनीं बिभ्राणामनुषात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे न कर्मणा न प्रजया धनेन त्यागेनैरेणमृततमाशुषो करेण नागन्निहितं गुहायां बिभ्राजते तद्यतयो विशन्ते वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ये ब्रह्मलोके दुपरान्तकाले परामृताः परिमुच्यन्ते सर्वे दग्धं विपापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसङ्गस्थम् तत्रापि दग्धं गगनं विशोकस्तस्मिन् यदन्तस्तदुवासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेतस्य यः परः स महेश्वरः श्रीमत्परमहंसपरिव्राजकाचार्यवर्य सर्वाक्यप्रमाणपारावारपारेण यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाध्यष्टाङ्गयोगानुष्ठाननिष्ठा तपश्चक्रवर्ते अनाद्यविच्छिन्न श्रीशङ्कराचार्यगुरुपरम्परा प्राप्ता षड्दर्शनस्थापनाचार्या व्याख्यानसिंहासनाधीश्वरा सकलनिगमागमसारहृदया साङ्ख्यत्रयप्रतिपादका वैदिकमार्गप्रवर्तका सर्वतन्त्रस्वतन्त्रा आदिराजधानी विद्यानगरमहाराजधानी कर्णाटकसिंहासनप्रतिष्ठापनाचार्या श्रीमद्राजाधिराजगुरु भूमण्डलाचार्या ऋष्यशृङ्गबलवनाधीश्वरा तुङ्गभद्रातीरवासी श्रीमद्विद्याशङ्करपादपद्माराधका श्रीमज्जगद्गुरु श्रीमद्विद्यातीर्थमहास्वामि गुरुकरकमलसञ्जाता श्रीमज्जगद्गुरु श्री श्रीभारतीतीर्थमहास्वामिना करकमलसञ्जाता श्रीमज्जगद्गुरु श्री श्रीविदुषे
भगं भक्षेद्याः भगप्रणेतर्भगसत्यरातो भगेवाञ्जयमुदवदन्नः भगप्रणोदनयगोभिरश्वैर्भगप्रगभिर्नमन्दस्याम उदेदानीं भगवन्दस्यामो तप्रवित्वबुधमध्ये
भागस्तन्निरस्वरेणाभुतेन